ॐ श्री गणेशाय नमः। अथ श्री ऋणमोचकमङ्गलस्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं। विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो। भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः। यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो। भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात् ततः। एभिर्द्वादशभिः श्लोकैर्यः। यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टिः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्येतत् पठनीयं सदा नृभिः। न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्ये अपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्र दुराराध्य भोगमुक्त जितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्र विष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरे धनदो युवा।